श्री हनुमत् सहस्रनाम स्तोत्र मंत्रस्य श्री रामचंद्र ऋषि अनुष्टुप् छन्दः श्री हनुमान हारुद्रो देवता ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीं इति शक्तिः किलिकिल रुरुकारेण इति कीलकम् लंका विध्वंसनेति कवचम् मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनम् सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम् गोष्पदीकृतवाराशिम् उच्चमस्तकमीश्वरम् ज्ञानमुद्रां च बिभ्राणम् सर्वालङ्कारभूषितम् वामहस्तसमाकृष्ट दशाश्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डम् हनूमन्तं विचिन्तयेत् ॐ हनुमान् श्रीपदो वायुपुत्रो रुद्रो नघो जरः अमृतुर्वीरवीरश्च ग्रामवासो जनाश्रयः धनरो निर्गुणशूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवशर्वपरो व्यक्तो व्यक्तो व्यक्तोदराधरः पिङ्गकेशः पिङ्गरोम श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर् विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽध विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वज्ञेय कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वम् तत्त्वगम्यः सुखो ह्यजः अञ्जनासूनर्व्यग्रो ग्रामशान्तो धराधरः भूर्भुवस्वर्मकार्लोको जनो लोकस्तपो व्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापको मलः शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः गोष्पदीकृतवाराशिः पूर्णकामोधरापतिः रक्षो ग्रहपुण्डरीकाक्ष शरणागतवत्सला जानकी प्राणदाता च रक्षः प्राणम् आहारः कः
जानकी प्राणदाता च रक्ष प्राणापहारकः पूर्णसत्त्वः पीतवासाः दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः बुभुक्कार हता रातिर्गर्वः पर्वतभेदनः हेतुमान् प्रांशुबीजं च विश्वभर्ता जगद्गुरुः जगद्दात्रा जगन्नाथो जगदेशो जनेश्वरः जगत्पिता हरिः श्रीशो गरुडस्मयभञ्जनः पादध्वजो वायुपुत्रो मितपुच्छो मितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्ट एव च रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदा शिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिकीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वातिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारी कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्काप्रसादभञ्जनः कृष्णकृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ता च मारिघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदपुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्ति पुण्यगति जगत्पावनपावनः देवेशोजितरोदश्च रामभक्तिविधायकः जाता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्राणसमीरनः विभीषणप्रियशूर पिप्पलाश्रयसिद्धिदः सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः लङ्केशनिधनस्थायी लङ्कादहकईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलकपिश पुण्यराशिर्द्वादश राशिगः सर्वाश्रयो प्रेमेयात्मा देवत्यादिनिवाकरः
लक्ष्मण प्राणदाता च सीता जीवन हेतुका रामध्येयो हृषीकेशो विष्णुभक्तो जटीबली देवारादिदत्ताः होता कर्ता हर्ता जगत्प्रभुः नगर ग्राम पालश्च शुद्धो बुद्धो निरन्तरः निरंजनो निर्विकल्पो गुणातीतो भयंकरः हनुमांश्च दुराराध्यश्च तत्साध्यो मरेश्वरः जानकी घनशोको तथा पहर्ता परात्परः वाङ्मयः सदसद्रूप कारणं प्रकृते परः भाग्यतो निर्मलो नेता उच्चलंका विदाहकः उच्चबद्धो यातुधानु यातुधान रिपुप्रियः चायपहारी भूतेषु लोकेशः सद्गतिप्रदः प्लवंगमेश्वर क्रोध क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पे विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावशुद्धास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुको वैरईश्वरः रविचन्द्रसुखसंयो गुरुकाव्यश्चनेश्वरः राहुकेतुर्मरुद्धोत धाता हर्ता समीरकः मशकीकृतदेवारि दैत्यारिर्मधुसूदनः कामः कपि कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वदाह विकव्यम् हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रतिनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्यो निजगन्धतो हन्यन्तकः विपाप्मा निष्कलङ्कश्च महान् महादंहकृतिः कं वायुः पृथिवीर्योपो विघ्निर्धिकालयेव च क्षेत्रज्ञक्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुरणाश्च केचरो भूचरो मनुः हिरण्मयुः पुराणाश्च केचरो भूचरो मनुः हिरण्यगर्भसूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्यगोदीश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितसङ्ख्य स्फूर्तिदातगुणाकर प्रतिग्रामस्थितसज्ज स्फूर्तिदाता गुणाकरः
नक्षत्रमाली भूतात्मा सुरविकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिरनुत्तमः। पुण्यश्लोकः पुरा रातिर्ज्योतिष्मान् सार्वदीपतिः किलिकिल्यारवक्त्रस्त भूतप्रेतपिशाचकः। ऋणत्रयहरसूक्ष्मा स्थूलसर्वगतिः पुमान् अपस्मारहरस्मर्ता श्रुतिर्गाधा स्मृतिर्मनुः। स्वर्गद्वारप्रजाद्वारो मोक्षद्वारकपीश्वरः नादरूपः परब्रह्म ब्रह्म ब्रह्म पुरातनः। एको नैको जनः शुक्लस्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः। तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यश बृहदनुर्बृहत्पादो बृहन्मूर्धा बृहत्सनः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहद्गणः। बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः। बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः। बृहच्चक्तिर्बृहद्वाञ्च फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः। देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः। उत्तराशास्तितश्रीदो दिव्यौषधवस्य खगः शाकामृगकपीन्द्रश्च पुराणः श्रुतिसञ्चरः। चतुरो ब्रह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठपुदिवीपतिः। पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिकालपरात्परः। मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः। शुद्धो बुद्ध्यो नित्यमुक्तो युक्ताकारो जयप्रदः प्रलयोमितमायश्च मायातीतो विमत्सरः। मायानिर्जितरक्षश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लोको मायानिर्वञ्चकः सुखः। सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सच्चसन्दः शरभः कलिपावनः। रसोरसज्ञः सम्मानो तपश्चक्षुच भैरवः
ग्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानदः नेति नेतीतगम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाकविरङ्गिराः भृगुर्वसिष्ठश्च वनो तुम्बुरार्णरतोमलः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रश्च विश्वपः याजको याजमान्यश्च पावकः पितरस्तदा श्रद्धा बुद्धिक्षमा तन्द्र मन्त्रो मन्त्रयुतः स्वरः मन्त्रो मन्त्रयुतः स्वरः मन्त्रो मन्त्रयुतः स्वरः राजेन्द्रो भूपति कण्ठमाली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः ईशपो भ्राता पिता माता च मारुती सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामचित् कामदहनः कामकाम्यफलप्रदः मुद्राहारी रक्षोग्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भयवरप्रदः दर्पः दर्पदो दृप्तः शतमूर्तिः अमूर्तिमान् महानिधिर्महाभागो महाभूगो महाददः महाकारो महायोगी महातेज महोद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्बोधिलङ्घनसिंहो नित्यो धर्मप्रमोदनः जितामित्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरिदक्षिणः सिद्धार्थ सिद्धिद सिद्धिसङ्कल्प सिद्धुहेतुका सप्तपातालभरणः सप्तर्षिगणवन्दितः सप्ताधिलङ्गनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोताश्वराश्रयः सप्तचन्दो निधिः सप्तचन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधावी कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषज्ञः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखघ्नो बन्धमोक्षदः
नवद्वार पुराधारो नवद्वार निकेतनः नर नारायण स्तुत्यो नरनादो महेश्वरः मेखली कवितीकज्जी ब्राजिष्णुर्षुः सारदिः मेखली कवितीकज्जी ब्राजिष्णुर्विष्णुसारदिः बहुयोजन विस्तीर्ण पुच्छ पुच्छ हतासुरः दुष्टग्रह निहन्ता च पिशाच ग्रहघातुकः बालग्रह विनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः शतमन्युः स्तुतः स्तुति स्तुति स्तोत्र महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोग्नहस्तो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामपरात्मकः समीरतनयो बोद्धा तत्त्वविद्याविशारदः अमोघो मोघवृद्धिश्च इष्टतो निष्ठानिशकः अर्धो अर्धापहारी च समर्थो रामसेवकः अर्धीधनसुरारातिः पुण्डरीकाक्षात्मभूः संकर्षणो विशुद्धात्मा विद्याराशिसुरेश्वरः अचलोद्धारको नित्यः सेतुकृदामसारथिः आनन्दः परमानन्दो मृत्युः कूर्मो निधिस्समः अचलोद्धारको नित्यः सेतुकृदामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिस्समः वराहो नारसिंहश्च वामनो यमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रमो जगतापतिः जगन्नाथ कपिश्रेष्ठ सर्ववास सदाश्रियः सुग्रीवादिस्तुतस्यान्तः सर्वकर्मप्लवङ्गमः नखदारतरक्षश्च नखायुधविशारदः कुशलसुदनशेषु वासुकिस्तक्षकः सर्वः कुशलसुदनशेषु वासुकिस्तक्षकस्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो गणाशनः कैवल्यदीपः कैवल्यो गरुडपन्नो गोगुरुः किल्या रामहतारातिगर्वः पर्वतवेदना वज्राङ्गो वज्रवेगश्च
भक्तो वज्र निवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रातपस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः सुस्तस्तोष्टास्य हो दुःखस्य मनपवनात्मजः पावनः पावनः कान्तो भक्तो गस्सहनो बलः मेघनादरिपुर्षेह नादसंहृतराक्षस मेघनादरिपुर्मेघ नादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशाः सताङ्गतिः श्रीकण्ठस्थिति कण्ठश्च सहाय सहनायकः अस्तूलस्त्वनर्नोद्भोर्गो देवः संस्कृतिनाशनः आध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधीः अस्तूलस्त्वनुद्भोर्गो देवः संस्कृतिनाशनः अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधीः अकलश्म सच्च हेतु सच्चग सच्च गोचरः सच्चगर्भ सच्च रूपः सच्च सच्च पराक्रमः अञ्जना प्राणलिङ्गश्च वायुवंशोद्भवः सुधी भद्ररूपो रुद्ररूपः पूरपचित्ररूपधृत् मैनका वन्दितः सूक्ष्मदर्शनो विजयो जयः क्रातदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्भुकण्ठप्रसन्नात्मा ह्रस्वनाशो मृकोधरः लम्बोष्टः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्दविग्रहोऽन्यनशासनः फल्गुनीनूनरव्रव्योग्रो योगात्मा योगतत्परः फल्गुनीसूनुरुव्यग्रो योगात्मा योगतत्परः योगवेद्यो योगरक्तो योगयोनिदिगम्बरः अकारादिचकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिंहसंस्तुतः परमेश्वरः श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः उलूखलमुखः सिंहसंस्तुतपरमेश्वरः श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरो जिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुकृद्वक्षस्कम्पनो भूमिकम्पनः हरिरुद्रानुकृद्वक्षकम्पनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा वीतरागः सुतिप्रियः
नागकन्या भयद्वंसी रुक्मवर्णकपालभृत् अनाकुलो भवोपायो न पायो वेदपारगः अक्षरपुरुषो लोकनाथ रक्षप्रभुदृढः अष्टाङ्गयोगफलभृत् सत्यसन्दः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरक्षुभृत दण्डो दशात्मकः ब्रह्मचारीन्द्रियरिपुर्भृत दण्डो दशात्मकः अप्रपञ्चः सदाचार शूरसेन विदारकः वृद्धप्रमोदस्यानन्द सप्तजिह्वापतिर्धरः नवद्वारपुराधारः प्रत्यगः सामगायकः षट्चक्रधामस्वल्लोको वयकृन्मानदो मदः सर्ववश्यकरः शक्तिर्नीचातनन्तमङ्गलः हस्तमूर्तिधरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुर्सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः लोहाङ्गः सर्वविद्धन्वी षट्कलस्यन्वयीश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपलो धर्मो धर्मप्रदुर्धरदः पञ्चविंशतितत्त्वज्ञा स्तारकः ब्रह्मतत्परः त्रिमार्गवसतिर्भीम सर्वदुःखनिबर्हणः पूर्यक्ष्वान्निर्गलः शूलीमालीगर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमालाविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जयो परिवारः सहस्रवदनकविः शाकिनीढाकिनीयक्षरक्षो भूतौघभञ्जनः सजो जातः कामगतिज्ञानमूर्तिर्यशत्करः शिम्भुतेजाः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञम् पौलस्य बलदर्पः सर्वलक्ष्मीप्रदः श्रीमानानन्दप्रियईडितः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियईडितः स्मृतिर्बीजं सुरेशानां संसारभयनाशनः उत्तमश्रीपरिवाकः श्रीपुदुर्गा च कामधृक् सदा गतिर्मातर्विश्वा रामपादाब्जषट्परः नीलप्रियो नीलवर्णो नीलवर्णप्रियसुहृत्।
रामदूतो लोकबन्धुरन्तरात्मा मनोरमा श्रीराम ध्यान कुद्वीर सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गति रामनामयः रामकार्यन्तर्गतश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशः प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारागतिर्गुरुः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीरामपादसेवादुरन्धरः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीरामपादसेवादुरन्धरः इति श्री आञ्जनेय सहस्रनामस्तोत्रम् सम्पूर्णम्।